छन्दः महासौरपादारिणे सूर्योपस्थाने विनियोगः नमो मो मित्रस्य वरुणस्य दक्षासे महादेवाय तदृतं सापर्यत दूरे दृशे देवताय केतवे दिवःपुत्राय सूर्याय शंसत सा मा सत्योर्तिः परिपातु विश्वतोऽद्यावात् यत्र ततनन्नानि च विश्वामन्यम् निवेशते यदे जाति विश्वाहो विश्वाहो देति सूर्याः न ते हरेव प्रतिभोगिमासते यदे नशेभिपदैनाकर्यसि प्राचीनामन्यतनो वर्तते रतपुतन्येन ज्योतिषायासि सूर्या येना सूर्य ज्योतिषा बाधासे तमो जगच्च विश्वाहुदयर्षि भानुः तेनास्मद्विश्वामनी रामनाः